शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृद्विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकाम्। परमात्मनः लक्षणम् अभवत्, इदानीं जीवलक्षणमाह। जीवेति जीवस्तु प्रतिशरीरं भिन्नो विभुर्नित्यश्च। तर्हि जीवस्य लक्षणं किम् इति नित्यज्ञानवत्वम् ईश्वरस्य लक्षणम् इत्युक्तम्। जीवस्य लक्षणं तु सुखादिकं जीवलक्षणं, सुखादिवत्वम्। सुख दुःख इच्छा द्वेष द्वेषः इति इतोपि स्पष्टतया वक्तव्यं चेत् इदानीं आत्मनः द्वैविध्यम् उक्त्वा द्विविधस्यापि आत्मनः लक्षणं चोक्तम्। इदानीम् आत्मा नाम किम्? आत्मा इति अतिरिक्तं किम् अपेक्षते वा न वा इति पूर्वपक्षखण्डनपुरस्सरम् उपस्थाप्यते। तत्र प्रथमः पूर्वपक्षः किं चार्वाकाणां भवति। ननु मनुष्योऽहं ब्राह्मणोऽहम् इत्यादौ सर्वत्र अहं प्रत्यये शरीरस्यैव विषयत्वात् शरीरमेव आत्मेति चेत् तर्हि शरीरमेव आत्मा। करपादादिमद्यत् शरीरमित्यनेन प्रकृते किं स्वीक्रियते? इदं स्थूलशरीरं यदस्ति दृश्यमानं तदेव। यतः मनुष्योऽहम् इति किम् आश्रित्य उच्यते? अस्माकं शरीरमेव खलु। अथवा पशुः अपि वदति वा किम् अहं मनुष्यः इति? न वदति। तर्हि आत्मा नाम अतिरिक्तः किमपि नास्ति, शरीरमेव इति पूर्वपक्षः। तर्हि तस्य समाधानं किं? न शरीरस्य करपादादिनाशे शरीरनाशात् आत्मनोऽपि नाशापत्तेः। शरीरं नाम किं? करपादाद्यवयवविशिष्ट अवयवी। करादिनाशे करपादादिनाशे तर्हि किं भवति? अवयवनाशे अवयविनः अपि नाशः भवति। तर्हि करादिनाशे सति करादिविशिष्टशरीरस्यापि नाशः। तावत्पर्यन्तं किं? प्रत्यहं नखादीनाम् उत्पत्तिर्भवति, केशस्य पतनं भवति। एते सर्वेपि शरीरस्य अवयवाः एव। तर्हि एतेषां सर्वेषां नाशे सति तद्विशिष्टस्य अवयविनः शरीरस्यापि नाशः इत्येव वक्तव्यम्। तर्हि तेन किं भवति? यदि शरीरमेव आत्मा स्यात् तर्हि आत्मनोऽपि नाशः स्यात्। नाशः भवतु, तेन किं? खिन्नश्छिन्नं तेन किं भवति? प्रत्यहं नाशः भवति, नूतनं पुनः उत्पद्यते इति चेत् तत्र किं तथा सति अन्यत्र उच्यते, तथापि अत्रैव ज्ञातुं शक्यते। बाल्ये अनुभूतस्य विषयस्य इदानीम् अस्माभिः स्मरणं भवति वा न वा? सर्वेषां न भवेत्, किन्तु केषाञ्चित् तु अवश्यं भवति। तर्हि अनन्तरम् अनुभवः एवं स्मरणं द्वयमपि कुत्र सम्भवति? येन अनुभूतं तेनैव स्मर्तुं शक्यते। मया अनुभूतस्य त्वया स्मरणं न सम्भवति। अतः तत्र मध्ये संस्कारः इति कश्चित् भावनाख्यसंस्कारः अस्माभिः अङ्गीक्रियते। इदं सर्वं किमाश्रित्य तिष्ठति? आत्मानम् आश्रित्य तिष्ठति इति वक्तव्यम्। यदि आत्मा नश्यति तर्हि किं भवति? अनुभवः अपि नश्यति, अनुभवजन्यसंस्कारोऽपि नश्यति। तर्हि संस्कारस्य अभावे कथं वा स्मरणं भवेत्? अतः स्मरणमपि न भवितुमर्हति। अतः यदि शरीरमेव आत्मा भवतु तस्य नाशेऽपि न क्लेशः इति वक्तुं नैव शक्यते। अतः शरीरमेव आत्मा इति न सम्भवति। तर्हि भवतु इन्द्रियमेव आत्मा भवतु इति चेत् नापि इन्द्रियाणामात्मत्वं। किमर्थम् इति चेत् तथा त्वेयोऽहं घटमद्राक्षं सोऽहमिदानीं स्मृशामि इत्यनुसन्धानाभावप्रसङ्गात्। यदि इन्द्रियमेव आत्मा स्यात् अस्माकं यदि पूर्वं यदा इन्द्रियं नाम किम् इत्युक्तौ विषयग्राहकं भवति, एवञ्च तस्य किञ्चित् स्थानमस्ति। किं? कृष्णताराग्रवर्ती नासाग्रवर्ती इति। यदि तत् स्थानं नष्टं भवति, इन्द्रियं नष्टं भवति, तर्हि किं भवति? इन्द्रियस्य स्थानस्य नाशे सति इन्द्रियस्यापि नाशः।
इन्द्रियं कार्यं न कुर्यात् तर्हि इन्द्रियमपि नष्टमित्येव वक्तव्यं। तर्हि अत्र किम् उच्यते, तर्हि भवतु तथा इति चेत् तदपि न सम्भवति। यदा चक्षुरिन्द्रियमासीत् कमपि एकं घटं स्पृष्टवान् दृष्टवांश्च, एकं घटं विशिष्टं यदस्ति तस्य कश्चन आकारविशेषः डिज़ैन् इत्यादिकमस्ति, तत् पश्यन् सः स्पृष्टवान् पूर्वम्। अनन्तरं कदाचित् किं चक्षुर्बन्धने सति यदि स्पृशति चेत् सः एवं पूर्वं यः दृष्टः घटः सः एव इदानीम् अस्ति, अहं तमेव घटं स्पृशामि इति सम्भवति। तद्वदेव पूर्वं कमपि विषयं सः दृष्टवान्, तदुत्तरं किम् इन्द्रियं नष्टं कस्माच्चित्, नाम एक्सिडेंट वा किमपि कारणवशात् रोगवशात् वा इन्द्रियं नष्टं चेत् यं विषयं सः पूर्वं दृष्टवान् स्पृष्टवांश्च दृष्टमंशमपि सः स्मरति। योऽहं घटमद्राक्षं सोऽहं स्पृशामि इति। अहम् इदानीं किं भवति, आत्मा नाम किम्, अहम् इति शब्देन आत्मा एव उच्यते। यदि आत्मा इन्द्रियमेव स्यात्, योऽहं घटमद्राक्षं सोऽहम् इति प्रत्यभिज्ञानं न सम्भवति। प्रत्यभिज्ञानं नाम किम्, पूर्वानुभूतस्य यदा स्मरणं तेन तस्यैव व्यक्तेः भेदः नास्ति तत्र। योऽहं सोऽहम्, अहम् इति तु साधारणमस्ति। तर्हि वस्तुगत्या यदि चक्षुरिन्द्रियमेव आत्मा स्यात् तर्हि तद् योऽहं सः अहं पदार्थः नष्टः। सोऽहमिदानीं स्पृशामि इति स्मरणं नैव सम्भवति। तत्र अहमंशस्य पुनः तत्र अनुसन्धानेन तत्र इदं नैव सम्भवति। यतः तदाश्रयस्य तस्य नाशात्, इन्द्रियस्य नाशात् सः यः दर्शनस्य आत्मा, दर्शनाश्रयः आत्मा यः, सः तु नष्टः। अतः प्रकृते प्रत्यभिज्ञानम् इत्येवादिकं यद्यदस्ति तत्सर्वमपि नैव सम्भवति। एवमेव तर्हि भवतु चक्षुरिन्द्रियेण इन्द्रियमात्मा इति खलु उच्यते, न तु चक्षुरिन्द्रियमात्मा इत्युच्यते। अतः इन्द्रियं नाम किं, पञ्चेन्द्रियाणि सन्ति अस्माकं, षडिन्द्रियाणि अथवा षडिन्द्रियाणि सन्ति। यद्यपि चक्षुरिन्द्रियं नष्टं तथापि त्वगिन्द्रियं तु अस्ति। अतः इन्द्रियस्य सर्वांशे नाशः इति नास्ति इत्यतः चक्षुरिन्द्रियेण दृष्टस्य विषयस्य अनन्तरम् एवं रीत्या अनुसन्धानं सम्भवति, यतः तत्र अन्यत् किञ्चित् इन्द्रियं तु अस्ति इति स्वीक्रियते। इति चेत् तदपि न सम्भवति। अन्यानुभूते अन्यानुसन्धान अयोगात्। मया अनुभूतः विषयः त्वया स्मर्तुं शक्यते वा, न शक्यते। तर्हि चक्षुरिन्द्रियेण दृष्टस्य विषयस्य कथं त्वगिन्द्रियेण स्मरणं, तदपि न सम्भवति। यदि इन्द्रियमेव आत्मा इत्युच्यते तर्हि चक्षुरिन्द्रियेण खलु दृष्टं, तर्हि चक्षुरिन्द्रियः तत् इन्द्रियं तत्र कर्ता। तेन अनुभूतस्य विषयस्य कथं वा अन्येन इन्द्रियेण स्मरणं, अन्येन अनुभूतस्य अन्येन स्मरणं न सम्भवति। अतः इन्द्रियमेव आत्मा इत्यपि न सम्यक्। तस्मात् देह इन्द्रिय व्यतिरिक्तः जीवः सुखादि वैचित्र्यात् प्रतिशरीरं भिन्नः। तस्मात् किं देहमपि आत्मा न इन्द्रियमपि आत्मा न, तर्हि किं तदुभाभ्यां व्यतिरिक्तः जीवः सः एव आत्मा। सोऽपि अनेकमिति किमर्थं स्वीकर्तव्यं, यथा ईश्वरः एकः तद्वत् जीवोऽपि एकः सम्भवति खलु इति चेत् सुखादि वैचित्र्यात् प्रतिशरीरं भिन्नः। कस्यचित् सुखं भवति, कस्यचित् दुःखं भवति। अतः तत्र एकमेव आत्मा जीवात्मा स्यात् तर्हि सर्वैः सुखं वा अनुभोक्तव्यं, सर्वैः एकदा एव दुःखं वा अनुभोक्तव्यं। तत्र वैचित्र्यं न सम्भवति। किन्तु वैचित्र्यं तु अनुभूयते। सुखादि वैचित्र्यात् प्रतिशरीरं भिन्नः जातं। तर्हि जीवस्य लक्षणमुक्तम्, आत्मनः देह इन्द्रिय व्यतिरिक्तत्वमुक्तम्। इदानीम् आत्मनः परिमाणं किम्, जीवस्तु प्रतिशरीरं भिन्नो विभुः नित्यश्च इति। विभुत्वं नित्यत्वमपि इदानीम् आगतमेव अस्ति। विभुत्वं किमिति, स च न परमाणु परिमाणः। जीवः किं परमाणुरूपो वा इति चेत् न, शरीरव्यापी सुखाद्यनुपलब्धिप्रसङ्गात्। यदि अणुपरिमाणः स्यात् आत्मा तर्हि किं भवति,
शरीरे सर्वत्र एकदा एव न तत् व्याप्तुं शक्नोति, कुत्रचिदेव स्यात्। किन्तु अस्माभिः शरीरे सर्वत्र सुखादिकम् अनुभूयते। अत्र कथमुच्यते इत्युक्तौ आतपे काले, घर्मकाले, यदा बहु घर्मः अस्ति तदा गङ्गायाम् अवतरामश्चेत् अस्माभिः शैत्यम् अनुभूयते वा, सुखम्। तर्हि तत् सुखं किं शरीरे सर्वत्र एकदा एव अनुभवामः उत तत्र तत्र शनैः ग्राड्युअली अनुभवामो वा इत्युक्तौ सर्वत्र युगपद् एकदा एव सुखम् अनुभवामः। तर्हि इदम् आत्मनः परिमाणुपरिमाणत्वेन सम्भवति इति उच्यते। तर्हि शरीरे खलु सर्वत्र शरीरव्यापि सुखाद्यनुपलब्धि प्रसंगात् इत्युक्तं। तर्हि शरीरे सर्वत्र सुखस्य उपलब्ध्यर्थं नाम तस्य अनुभवार्थं शरीरं यावदस्ति तावदेव आत्मा भवतु। किमर्थं बृहत् इति विभु इति सर्वत्र व्यापृतत्वं तस्य अङ्गीकर्तव्यं। मध्यमपरिमाणमेव भवतु, नाम शरीरं यावदस्ति तावदेव। नाम परिमाणं त्रिविधं भवति। परममहत्परिमाणं नाम सर्वत्र विद्यमानं प्रमाणं सर्वत्र व्यापृतं स्यात्, मध्यमपरिमाणं स्यात्, अणुपरिमाणं वा स्यात्। अणुपरिमाणं न सम्भवति, तर्हि मध्यमपरिमाणं भवतु। न मध्यमपरिमाणः तथा सति अनित्यत्वप्रसङ्गेन कृतानाकृताभ्यागमप्रसङ्गात्। मध्यमपरिमाणं यन्मध्यमपरिमाणं तदनित्यम् इति व्याप्तिः। यद्यत् मध्यमपरिमाणं भवति, यद्यत् मध्यमपरिमाणविशिष्टं वा भवति तत् किं भवति, अनित्यम्। तर्हि भवतु, अस्य मध्यपरिमाणत्वम् अङ्गीकुर्मः, क्लेशः किम्, अनित्यत्वमपि अङ्गीकुर्मः इति चेत् कृतहान अकृत अभ्यागमप्रसङ्गात्। कृतस्य हानम् अकृतस्य अभ्यागमः। कस्य कृतस्य हानं, कृतस्य पुण्यकर्मणः अथवा कस्यचित् पापकर्मणः वा नाशः, अकृतस्य पुण्यपापकर्मणाम् अभ्यागमः इति अभिप्रायः अत्र। नाम कश्चित् जनः अत्यन्तं धनिककुले उत्पद्यते, कश्चित् अत्यन्तं हीनकुलं नाम धनरहित वंशे उत्पद्यते, कश्चित् अत्यन्तं सुखम् अनुभवति, कश्चित् अत्यन्तं दुःखम् अनुभवति इति इदम् अनुभूयते अस्माभिः। नाम कश्चित् यद्यपि धनिककुले उत्पद्यते तथापि सः बहु दुःखम् अनुभवति, तस्य आरोग्यं वा किमपि न भवेत्। कश्चित् अत्यन्तं निर्धनकुले सः जन्म प्राप्नोति, जायते, तथापि सः समीचीनं सुखम् अनुभवति इति इदं वैचित्र्यमस्ति। इदं वैचित्र्यं यदस्ति तत् पापपुण्यानाम् अङ्गीकारं विना नैव सम्भवति। इदं वैचित्र्यं। यदि सुखम् अनुभूयते तर्हि तत् पुण्यस्य फलं, यदि दुःखम् अनुभूयते तत् पापस्य फलम् इत्येव कार्यकारणभावः। किमपि अकस्मात् नाङ्गीक्रियते अस्माभिः। आस्तिकदर्शनेषु कारणं विना किमपि कार्यं न भवति। यदि कारणं न दृश्यते तर्हि अदृष्टं तत्र कारणम् इति उच्यते। अदृष्टं नाम किं, पापपुण्ये न दृश्यते खलु तत्। तर्हि इदानीम् अनन्तरम् अस्माभिः किमुच्यते, यः पुण्यं कर्म करोति सः स्वर्गं वा गच्छति इत्यादिकम् अपि वेदेनापि स्वर्गादि सत्ता अस्तित्वं तावत् निश्चीयते इत्यादिकम् अस्ति। इदानीं कृतस्य हानः, यदि पुण्यकर्म कृतं न, पुण्यजनकं धार्मिकं कार्यं किञ्चित् कृतं, तस्य फलं नष्टं भवेत्। एवम् अकृतस्य अभ्यागमः, यत् न कृतं पुण्यं वा पापं वा तद् आगतं स्यात्। इदानीं कृतस्य तर्हि किं भवति, धार्मिकं कार्यं कर्तव्यमित्येव नियमः नास्ति। यतः धार्मिकं कार्यं क्रियते चेदपि तस्य फलं यतः देयः धर्मः सः नश्यत्येव। एवम् अधार्मिकं कार्यं क्रियते चेदपि तस्यापि नाशो भवति। तर्हि धार्मिकमेव कार्यं, वेदविहितं कार्यं कर्तव्यमित्यत्र किं नियमः। एवम् इदं क्रियते चेदेव सम्यक् भवति, अन्यथा तु किं दुर्गतिर्भवति इति यदुच्यते तत्सर्वं नास्ति। इदानीं येन केनापि सुखम् अनुभोक्तुं शक्यते, येन केनापि दुःखम् अनुभोक्तुं शक्यते इत्युक्तौ कृतः न अकृत अभ्यागमः इति प्रसङ्गः तत्र भवेत्। तस्मात् नित्यो विभुर्जीवः। अतः आत्मा नित्यः, मध्यमपरिमाणत्वे तावत् नित्यत्वं न सम्भवति,
परमाणुपरिमाणं तु न सम्भवति, अतः अवशिष्टं किं परममहत्परिमाणं नाम विभुत्वं सर्वमूर्तद्रव्यसंयोगित्वरूपं तस्य विभुत्वम् अङ्गीकर्तव्यमेव इति उच्यते। सुखाद्युपलब्धिसाधनमिन्द्रियं मनः तच्च प्रत्यात्मनीयतत्वात् अनन्तं प्रमाणरूपं नित्यं च मनसो लक्षणमाह सुखेति। स्पर्शरहितत्वे सति क्रियावत्वं मनसो लक्षणम्। किं स्पर्शरहितत्वे सति क्रियावत्वं, क्रियावत्वं यदि न निवेश्यते स्पर्शरहितत्वं मात्रमुच्यते तर्हि आकाशादौ अतिव्याप्तिः। आकाशकालदिगात्मसु स्पर्शरहितत्वम् अस्ति, अतः क्रियावत्वं क्रियावत्वं तेषु नास्ति, यतः तेषां विभुत्वात्। पूर्वमपि चिन्तितं कुतः तत्र क्रिया नास्ति इत्युक्तौ अपेक्षा नास्ति। क्रियायाः कुत्र अपेक्षा? यत्र नास्ति तत्र गन्तुं खलु तत्र प्राप्तुं वा क्रियायाः अपेक्षा भवति। तर्हि तत्र क्रियायाः अपेक्षा एव नास्ति इत्यतः तत्र क्रिया नास्ति। क्रियावत्वमात्रमुच्यते चेत् किं भवति? पृथिव्यादिचतुष्टये अतिव्याप्तिः, अतः स्पर्शरहितत्वम् इति निवेशनीयम्। मनः विभजते तच्चेति तच्च एकैकं मनः एकैकस्यात्मनः आवश्यकम् इत्यात्मनाम् अनेकत्वात् मनसोऽप्यनेकत्वमित्यर्थः। मनः नाना, किमर्थम्? आत्मानः नाना इति कृत्वा। अनेके आत्मानः, प्रत्येकमपि आत्मानं प्रति एकः मनः अपेक्षते, एकं मनः अपेक्षते इति कृत्वा तच्च अनुरूपम् इति। तच्च प्रत्यात्मनियतत्वात् अनन्तं। प्रत्यात्मनियतत्वात् नाम एकैकमात्मानं प्रति एकैकं मनः इति प्रत्यात्मनियतत्वम् अस्ति मनः, अतः अनन्ताः आत्मानः इति कृत्वा अनन्तानि मनांसि। अनन्तरम् अनुरूपम्। अनुरूपम् इति किमर्थम् अङ्गीकर्तव्यम्? मध्यमपरिमाणं भवतु इति चेत् यन्मध्यमपरिमाणं तदनित्यम् इति पूर्वमुक्तमेव अस्ति, तस्य अनित्यत्वं स्यात्। अतः अनित्यत्वप्रसङ्गात् मध्यमपरिमाणं सम्भवति। तर्हि भवतु आत्मवत् मनः अपि सर्वत्र भवतु, व्यापृतं विपरिमाणमेव भवतु, किमर्थं तस्य अणुपरिमाणम् अङ्गीकर्तव्यम् इति चेत् ननु मनः विभु स्पर्शरहितद्रव्यत्वात् आकाशादिवत् इति चेत् अहम् अनुमानप्रमाणेन तस्य विभुत्वं साधयामि इति पूर्वपक्षी वदति। स्पर्शरहितद्रव्यत्वं, स्पर्शरहितत्वे सति द्रव्यत्वम् इत्ययं हेतुः कुत्र अस्ति? आकाशादि आकाशादि कुत्र? वायु। आकाश काल दिक् आत्मसु। आत्मसु एव वा, मनसि नास्ति वा? आम्, मनसि अपि स्पर्शरहितद्रव्यत्वं। तर्हि अनन्तरं मनः अतिरिच्य, इदानीं मनः पक्षः इति कृत्वा तदतिरिच्य आकाशकालदिगात्मसु सर्वत्रापि विभुत्वमस्ति। तर्हि यत्र यत्र स्पर्शरहितद्रव्यत्वम् आकाशादिषु तत्र विभुत्वम्, अतः मनः अपि विभुः भवतु इति चेन्न। यदि मनसः विभुत्वम् अङ्गीक्रियते आत्ममनस्संयोगस्य असमवायिकारणस्याभावात् ज्ञानानुत्पत्तिप्रसङ्गात्। ज्ञानसामान्यं प्रति किम् असमवायिकारणम्? आत्ममनस्संयोगः इति वक्तव्यम्। संयोगः किं रूपः? पूर्वमपि आगतं, द्विविधः भवति संयोगः। न श्रूयते? हस्तपुस्तकसंयोगः, कायपुस्तक। तदेव द्विविधः संयोगः इति न्यायबोधिन्याम् आगतं। क्रियाजन्यः संयोगजन्यः। किम्? उत्पत्तिविनाशस्थलेपि घटस्थले उत्पन्नविनष्टघटस्थलेपि चिन्तितम् इदम्। तर्हि क्रिया अपेक्षते, क्रिया एव आत्ममनस्संयोगो भवति। तर्हि यदि विभुत्वं मनसः अपि विभुत्वम् आत्मनः अपि विभुत्वं चेत् आत्ममनसोः संयोगः सम्भवति वा? क्रियां विना। विभुत्वे क्रिया न सम्भवति, क्रियारहितत्वं विभुत्वे। तर्हि आत्मनस्संयोगः एव न सम्भवति इति कृत्वा ज्ञानसामान्यं प्रति यद् असमवायिकारणम् आत्मनस्संयोगः तस्य असम्भवात् ज्ञानमेव न स्यात्।
न च विभुद्वयसंयोगोऽस्तु भवतु, किन्तु अत्र तु एक्सेप्शन् किमिति ज्ञान आत्मनस्संयोगः विभुत्वेपि आत्मनसोः विभुत्वेपि आत्मनस्संयोगः अङ्गीक्रियतां, विभुद्वयसंयोगः अस्तु अङ्गीक्रियते। तृतीयः अपि कश्चन संयोगः सः विभुद्वयसंयोगः, क्रियाजन्यः संयोगजन्यः विभुद्वयसंयोगश्च इति स्वीकुर्मः। इति चेत् तथा सति तत्संयोगस्य नित्यत्वेन सुषुप्त्यभावप्रसङ्गात् विभुद्वयसंयोगः नित्यः भवेत्। यतः किमर्थं विभुद्वयं नित्यं सर्वत्र व्यापृतं, तर्हि सर्वदा संयुक्तौ तर्हि किं भवति, सर्वदा आत्मनस्संयोगः अस्ति इति कृत्वा सर्वदा ज्ञानम् उत्पद्येत इत्येकम्। अनन्तरं सुषुप्तिः इति नैव स्यात्। सुषुप्तौ किं भवति, ज्ञानसामान्याभावः, ज्ञान यत्किञ्चिदपि ज्ञानं न भवति चेदेव सुषुप्तिः इत्युच्यते। तत् इदानीं न स्यात्। तर्हि अत्र भवतु, अत्र एतावत्पर्यन्तं भवतु। अग्रे किञ्चित् वक्तव्यमस्ति, तथापि इदानीमेव तदपि वदामि चेत् किञ्चित् क्लेशः भवेत्। अतः एतावत्पर्यन्तं भवतु, चिन्तनं कृत्वा तदुत्तरं भवतु।